ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ನರಸಿಂಹದೇವರು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಮತ್ತು ದಯಾಳು ದೇವರು. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀರಾಮದೇವರು ಬರೆದ ಶ್ರೀ ನರಸಿಂಹದೇವರ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀರಾಮಕೃತ ಶ್ರೀ ನರಸಿಂಹ ಪಂಚಾಮೃತ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ದುಷ್ಟಶಕ್ತಿಗಳು ಮತ್ತು ದುಃಖಗಳು ಹತ್ತಿರವೂ ಬರುವುದಿಲ್ಲ. ಅತೀವ ಲಕ್ಷ್ಮಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಅಂದರೆ ಅಪಾರ ಧನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಎಂದು. ಜೊತೆಗೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವುದರಿಂದ ಕೀರ್ತಿ ಲಭಿಸುತ್ತದೆ, ವಿದ್ಯೆ ಬುದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಇಷ್ಟ ಸಿದ್ಧಿಯಾಗುತ್ತದೆ, ಧೈರ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಅಪರಾಧಗಳಿಗೆ ಕ್ಷಮೆ ಸಿಗುತ್ತದೆ ಮತ್ತು ಪಾಪಗಳು ನಾಶವಾಗಿ ಹೋಗುತ್ತವೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ದುರ್ಗೆ ತಾಯಿ ಯಾವ ಅಸುರನನ್ನು ಸಂಹರಿಸಿದರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ದುರ್ಗಮಾಸುರನನ್ನು. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶ್ರೀದೇವಿ ಎಚ್ ಎಸ್. ಶ್ರೀದೇವಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಶ್ರೀ ನರಸಿಂಹದೇವರು ಯಾವುದರಿಂದ ಹೊರಬಂದರು? ಎ ಹೂವಿನಿಂದ, ಬಿ ಕಂಬದಿಂದ, ಸಿ ಮರದಿಂದ, ಡಿ ವಸ್ತ್ರದಿಂದ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ರಾಮಕೃತ ಶ್ರೀ ನರಸಿಂಹ ಪಂಚಾಮೃತ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿ ಮತ್ತು ವಿಶ್ವಾಸದಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ನರಸಿಂಹಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಅಗರಬತ್ತಿ ಸ್ಟ್ಯಾಂಡ್ ಅನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅಗರಬತ್ತಿ ಸ್ಟ್ಯಾಂಡ್ ಅನ್ನು ಖರೀದಿಸಬಹುದು. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्द ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति। तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान्। विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति। तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान्। विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति। तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति। तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि।